मामपणुद्यः जत्सकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावशपत्नमृद्धम् राज्यं शूराणामपि चाधिपत्यम् संजय उवाच एवमुक्ता ऋषिकेशं गुडाकेश परन्दपः न जत्सैति गोविन्दमुक्ता तस्मिन् बभूवः तमुवाच ऋषिकेश प्रासन्नेव भारत शनयोर्भयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्न शोचस्तन् प्रज्ञावादंश्च भाषते गदासु न गदासुश्च नाम शोचन्ति पंडिता नत्यवाहं जातनाशं नत्तन्मेमि जनाधिपः न चैव न भविष्याम सर्वे वयः अतः परं देहिनोऽस्मिन् जगा देहे कौमारं यौवनं जरा तथा देहान्तरः प्राप्तिर्धीरस्तत्र न मुह्यति मत्रा स्पर्शास्तु कौन्तेय शीतोष्णशुखदुःखदा आगामपायिनो वित्तास्तं स्थितिगस्य भारत जङ्गहीनवधन्ते ते पुरुषं पुरुषर्षभ समादुः सुगन्धीरं सौमृतत्वाय गणपते नाशतो विद्यते भावो नाभावो विद्यते शत उभयोरपि दृष्टन्त स्तनस्तत्तदर्शिभिः अविनाशी तु तद्विद्धि जेन सर्वविदं तमं विना समव्ययस्वास न कश्चित् कर्तुमोरुषि अन्तबन्धु इमे देहा नित्यशक्ता शरीरिणः अनाशीनो प्रमेयस्य तस्माद् युद्धस्य भारत जयेनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भवितवान् भूय अजो नित्यं शास्त्रस्तं पुराणो न हन्यते हन्यमाने शरीरे वेदा विना शिनन्नित्यं जयेनमजमव्ययं कथं स पुरुषः पार्थ कन्धाते हतीन्तीकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संजाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्तापो न शोषयति मारुत अच्छिद्योऽयमदज्योऽयमक्लिद्दुःस्स एव च नित्यः सर्वगतः स्थाणुर्लोचन् सनातन अव्यक्तोय चिन्तोय अविकर्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथो चैनं नित्यजातं नित्यं मामन्नशेमृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युध्रुवं जन्ममृतस्य च तस्माद् परिहार्यते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवणः आश्चर्यवत् पश्यति कश्चिदेन्माश्चर्यवत् तथैव चान्यः आश्चर्यचैनमन्यः शृणोति सूत्रापेणं वेद न चैव कश्चित् देहि नित्यमबद्धोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि सधर्ममोऽपि चाविक्ख न विकम्पितुमर्हसि धर्माद्धि दुज्जा चैवन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपन्नं सर्गदारमुपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमिदृशम् अथो चेत्त्वमिमं धर्मं संग्रामं न करिष्यसि ततः सधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि अधश्यन्ति ते वयं सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते कामात्मानः सर्गपरा जन्म कर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां त्वया प्रहीतचेतसां भवशायात्मिका विद्धि
समाधो न विधीयते त्रैगुण्या विषया वेद निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्तस्थो निर्योगः क्षेमात् भवान् जावानर्थोदपाणे सर्वतः संस्कृतोदके तावान् सर्वेषु वेदेषु ब्रह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते सन्नस्तकर्मणि योगस्तः कुरु कर्माणि सन्नस्तः धनञ्जय सिद्धसिद्धो समो भूत्वा समत्तं योग उच्यते दुरेण झपरं कर्म बुद्धिर्योगात् धनञ्जय बुद्धो शरणमन्निच्य कृपणः फलहेतव बुद्धियुक्तो जहातीय उभेषु कृतदुष्कृते तस्मात् योगाय युज्यस्य योगः कर्मकौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्म बन्धविनिर्मुक्तः फलं गच्छन्तः वयं यदा ते मोहकुलीलं बुद्धिर्बोधितरिष्यति तदा गन्तासु निर्भेदं श्रोतव्यस्य श्रुतस्य च श्रुतिभिः प्रतिपन्नाते यदा धास्तति निश्चला समाधावचला बुद्धिस्तदा योगोमवाप्स्यसि अर्जुनोवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितोधि किं प्रभाषेत किमाशेत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतम् आत्तन्नेवात्तनातुष्ट स्थितप्रज्ञस्तदुच्यते दुःखं दिग्नमनः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते ज सर्वत्राणभिस्नेयस्तत्तत्प्राप्य शुभाशुभं नाभिनन्दिति नद्यस्ति तस्य प्रज्ञा प्रतिष्ठिता यदा संहारते ते चायं कुर्विन्नानिव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसो वर्जं रसोपस्य परं दृष्टानि वर्तते जतोऽधोऽपि कौन्तेय पुरुषस्य विपश्चित इन्द्रियाणि प्रमादीनि हरन्ति प्रशमं मनः तानि सर्वाणि संयम्य जित्वा शीतमत्पर वशे यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंस संगस्तेषुपजायते संगात् संजायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सन्मोहः सन्मोहात् स्मृतिभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयाणीन्द्रियैश्चरन् आत्मवैश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ज्यासु बुद्धिपर्यवतिष्ठति नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयत शान्ति प्रशान्तस्य कुतो सुखम् इन्द्रियाणां हि चरतां जन्मनो विधीयते तादृश हरति प्रज्ञां वायुर्नावमिवांसि तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता जानीषा सर्वभूतानां तस्यां जागृति संयमे यस्या जागृति भूतानि सानीषा पश्यतो मुने आपूर्यमानमचलप्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामाजं प्रविशन्ति सर्वे शान्तिमप्नोति न कामकामी विहाय कामान् च सर्वान् पुमान् सरति निष्प्रह निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुच्यति स्थिता सामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति इति श्री महाभारती
शतसहस्रां संहितायां वैयासिकां विश्वकर्मणि श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे शंखयोगो नाम द्वितीयोऽध्याय। तृतीयोऽध्याय कर्मयोगः। जयसीचित् कर्मण्यस्ते मता बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मां नियजसि केशव। वैमिश्रे श्रेणैव वाक्येन बुद्धिं मयोषीव मे तदेकं वद निश्चित्त येन श्रेयोऽवाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्तमया नघ ज्ञानयोगेन संखानं कर्मयोगेन योगिनं न कर्मणामणारम्भः नैष्कर्मं पुरुषस्नुते न च संनाशनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्त कर्मकृत् कार्जते झवसः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य जास्ते मनसा शरणम्। इन्द्रियार्थात् विमूढात्मा मिथ्याचारः उच्यते यस्त्विन्द्रियाणि मनसा नियम्यमानभतेर्जुन। कर्मेन्द्रियैः कर्मयोगमशक्तः स विशिष्यते नियतं कुर्म कर्म त्वं कर्मज्यायो झकर्मण शरीरजत्रापि च तेन प्रसिद्धेद कर्मण। यज्ञार्थात् कर्मण्यर्थ लोकोऽयं कर्मबन्धन तस्मात् कर्म कौन्तेय मुक्तसंग समाचर सा योग्या प्रजा शिष्टा पुरवाचो प्रजापति। अनेन पशविश्वद्धवेश बुद्धिष्ट कामधु देवान् भावयतानेन देवा भावयन्तु परस्परं भावयन्त श्रेयः परमवाप्स्यत। इष्टान् भोगानि वो देवा दस्यन्ते यज्ञभाविता तैर्दत्तान् प्रदायिभ्यो यो भुङ्क्तेस्तेन एव स यज्ञा प्रजासिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वरं पापा ये पचन्त्वात्मकारणात् अन्नाद् भवन्ति भूतानि पर्जन्यादन्न संभव यज्ञाद् भवति पर्जन्यो यज्ञात् कर्म समुद्भव कर्म ब्रह्मोद्भवं विद्धि ब्रह्मास्कर समुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्ययज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हज। अघायुरिन्द्रियाणामो मोहं पार्थ सा जीवति तस्मात् तमतिरेव श्रद्धा तृप्तश्च मानवः आत्मन्नेव च सन्तुष्ट तस्य कार्यं न विद्यते नैव तस्य कृतेनार्तो न कृतेनः कश्चन न चास्य सर्वभूतेषु कश्चिदर्थवपाश्रयः। न बुद्धिर्भेदं जनयेदज्ञानं कर्मसङ्गिनां योजयेत् सर्वकर्माणि विद्वान् युक्तसमाचरन्। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। प्रकृतेर्गुणसन्मूढः सज्जन्ते गुणकर्मसु तान् कृष्णविदो वन्दान् कृष्णभिन्न विचारयेत्। मयि सर्वाणि कर्माणि सन्नश्च भक्तचेतसः निराशीर्निर्ममो भूत्वा युद्धस्य विगतज्जर। ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवः श्रद्धावन्तो न श्रूयन्तो मुच्यन्ते ते विकर्मभिः। ये ते दब्ब श्रूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः। सदृशं चेष्टते स्वस्वा प्रकृतिर्ज्ञानमानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यसि। इन्द्रियाश्चन्द्रियासार्थे रागद्वेषमवस्थितो तयोर्नवशमागच्छेत् तोजस्य परिपन्थिनो। श्रेयांशधर्मविगुण
परधर्मास्तनुष्ठितः सधर्मे निधनं श्रेयः परधर्मो भयावह। अर्जुनोवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुष अन्येच्छन् नो विवर्ष्णेय बलादीव नियोजितः। श्री भगवानुवाच काम एष क्रोध एष रजगुण समुद्भव महाशनो महापाप्नो विद्येय म्यवैरिणम् धूमेनाव्रियते पुण्यं यथादर्शमलेन च जातल्वेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनोबुद्धिरस्ताधिष्ठानमुच्यते एतैर्विमोहत्येष ज्ञानमावृत्तदेहिनम् तस्मात् तमिन्द्रियाणाद्दु नियम्मा भरतर्षभ पाप्मानं प्रजहि जेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परन्नाहुरिन्द्रियेभ्यः परं मनः मनसस्तु परं बुद्धिः यो बुद्धे परशस्तु स एवं बुद्धे परं बुद्धा संस्तभ्यात्तनमात्मनः जयि शत्रुं महाबाहु कामरूपं दुराशदम्। इति श्री महाभारते शतसहस्रां संहितायां वैयासिकां विश्वपर्वणि श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। चतुर्थोऽध्याय ज्ञानयोगः। श्री भगवानुवाच एवं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान् मनवे प्राह मनुरीक्षा कविब्रवीत् एवं परंपरा प्राप्तमिमं राजर्षयो विदुः सकाले निहमता योगनष्टः परन्तप स एवायं मया तिद्ध योगप्रक्तपुरातनः भक्तोऽसि मे सखा चेति रहस्यं चेदुत्तमम्। अर्जुनोवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां तमादौ प्रोक्तवानिति। श्री भगवानुवाच बहूनि मे व्यतीतानि वर्तमानानि च अर्जुन त्वान्नहं वेद सर्वाणि न तं वेत्त परन्तप अजोऽपि सन्नमयात्ता भूतनामीश्वरोऽपि सन् प्रकृतिं सामुदिष्टाय सम्भवात्माय मायया जदा जदा हि धर्मस्य ग्लानिर्भवति भारत अभूत्वानम् अधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि जुगे जुगे। जन्म कर्म च मे दिव्यं यो वेत्ति तत्ततः तत्त्वादेहं पुनर्जन्म नैति मामेति सुरजन वीतराग भय क्रोधा मनमया मामुपश्रितः बहवो ज्ञान तपसा भूता मद्भावमागता जे यथा मां प्रबद्धन्ते तंस्तथैव भजाम्यहं मम वर्तानुवर्तन्ते मनुष्याः पार्थ सर्वशः कांक्षन्तकर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्णं मया सृष्टं गुणकर्म विभागशः तस्य